శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్ నూతిభిः सीदसाधनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्. भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांतिः. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं भज्मि सत्यं भज्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरतात् अवदक्षिणातात् अवचोर्ध्वतात् अवाधरतात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मा विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्तु वरोम्. गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परधरः अध्येन्दुलसितम् तारेण रद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम्
अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुंहिता सन्धिः सैषा गणेशभृत्या गणकऋषि निःश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तम् चतुर्हस्तम् भाषमङ्कुशधारिणम् रथम् च वरदम् हस्तैर्बिभ्राणम् मूषगध्वजम् रक्तम् लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् सदृश्यादो प्रकृतेः पुरुषात् परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतत्परमान् नित्यम् विश्वम् नारायणम् हरिम् विश्वमेवेदम् पुरुषस्तद्विष्णोपजीवते पदिम् विश्वस्यात्मेश्वरम् शाश्वतकम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मत्वम् नारायणः परः नारायणपरो ध्यानम् नारायणः परः यस्य किञ्चित् जगत् सर्वम् दृश्यते श्रूयते अन्तर्बहिस्ततः सर्वम् व्याप्य नारायणस्थितः अनन्तमृतम् कवितम् समुश्रयन्तम् विश्वशम्भुवम् पद्मगोणप्रदेशादिकम् हृदयम् चाप्यतोमुखम् अतो निष्क्याविनस्यान्तेनाप्यामुपरिदर्शते बालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततम् शिलाभिस्तुलम् भक्त्याघोषसन्निभम् तस्यान्ते सुशिरकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये मानग्निर्विश्वाप्तिर्विश्वतोमुखः सोऽग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः यदयघोर्तमदस्यायीरश्मयस्त्रत्रिसन्दरः सन्नागयस्वम् देहमापादतलमस्तकः तस्य मध्ये वृणीयाणियोर्ध्वा विवस्थितः एततो यदमध्यस्था विद्युल्लेखे भवास्वनः देवारशोकमत्कन्वे भेदाभास्वत्यनोपमा तस्याः शिखाया मध्ये परमात्मा विवस्थितः सब्रह्म शिवस्वोक्षरः परमस्वराट् सत्यम् परम् ब्रह्मपुरङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् सहना भवतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावतीतमसमाविद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् महागणपते नमोस्तुते महागणपते नमोस्तुते
గోకుల నందన గోపాల కృష్ణ రామ గోవింద గోకుల నందన గోపాల రామ గోవింద గోకుల నందన గోపాల రామ గోవింద గోకుల నందన గోపాల కృష్ణ గోవింద జై బృందావన గోపాల రామ కృష్ణ గోవింద జై బృందావన గోపాల కృష్ణ గోవింద
साई गोपाला जगदोधारा साई नंदलाला चोरा मुरली वाला चोरा मुरली वाला शांति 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 समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।